परन्तप येषाम् त्वन्तगतम् पापम् जनाना पुण्यकर्मणाम् ए द्वन्द्वमोहनिर्मुक्ताः भजन्ते माम् दृढव्रताः जरामरणमोक्षाय मामाश्रित्ययतन्ति ये ते ब्रह्म तद्विदुः कृत्स्नम् अध्यात्मम् कर्म चाखिलम् साधिभूताधिदैवम् साधि भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगो नाम सप्तमो नैव नै रूपेण चतुर्भुजेन सहस्रभावो भव श्रीभगवानुवाच मया प्रसन्नेन तवार्जुनेदम् म् परम् दर्शितमात्मयोगात् तेजोमयम् विश्वमनन्तमाद्यम् यन्मे त्वदन्येन न दृष्टपूर्वम् न वेद यज्ञाध्ययनैर्न दानैः न च क्रियाभिर्न तपोभिरुग्रैः एवम् रूपशक्त्याहम् नृ लोके द्रष्टुम् त्वलन्येन कुरु प्रवीरा मा ते च सञ्जय उवाच इत्यर्जुनम् वासुदेवस्तथोक्त्वा स्वतम् रूपम् दर्शयामास भूयः आश्वासयामास शभीरीनम् भूत्वा पुनः सौम्यवहुर्महात्मा अर्जुन उवाच ऋष्वेदम् मानुषम् रूपम् तव सौम्यम् जनादना इदानीमस्मि संवृत्